हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मा वह तां मा वह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामास्वं पुरुषानहम् अशुपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीं पहवे श्रीर्मां देवी जुस्तां कामसोस्मितां हिरण्यप्राकारमाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेन्नस्यतां त्वां वृणे आदित्यवर्णे तप्सो धियातो वनस्पतिस्थो वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्बुध मे गृहात् गन्धद्वारा दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसा काममाकूतिं वाचः सत्यसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवसमे गृहे निचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मा वह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो मा वह तां मा वह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानहं यः शुचिः प्रेतो भूत्वा जुह्यादाजिमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सत्तं जपेत पद्मानने पद्मूरु पद्माक्षी पद्मसंभवे त्वां मां भजसु पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुस्तां देवी सर्वकामांश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनुमश्नुते वैनते सोमं पिबतो वित्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न तमात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु ते विभावरी दिवो भ्रस्य विद्युतः रोहन्तु सर्वबीजानि ओ ब्रह्मदिशो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्सो सा या पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनानाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैः मणिगणिखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवः ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां
भजे हिमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्य शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकर प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियं विष्णोः प्रियसखीं देवीं नमामि अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्वमायुष्यमारोग्यमाविधात् पवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यं पापक्षुदमृत्युः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। या एवं वेद ओम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।